कुबेरो धनदश्रीद राजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनाग समाराध्यो नवसंख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः यज्ञिको यजनासक्त यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य विजयद्गमनमानसः विजयो विमलो वन्द्यो वन्दारूजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्द सर्वशक्ति समन्वितः सामदानरतः सौम्य सर्वबाधा निवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्ड प्रवर्तकः अव्ययोर्चन सम्प्रीतः अमृतास्वादनप्रियः अलकापुर संवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्त अव्यक्तो बलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभ सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वत शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योतिः परात्परः शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्न तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुष श्रियं देवेन्द्रसन्निभम् इति श्रीकुबेरस्तोत्रम्।